ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा
ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा
ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ श्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिके देवी शापानुग्रहं कुरु कुरु स्वाहा